ओम श्री गुरुभ्यो नमः हरि ओम यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्नाः श्रीलङ्कीर्तये देता एव देवताः प्रीणाति पर्याप्त्या अनन्तरायाय सर्वस्तोमोदिरात्र उत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति शतं जीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुर्मरुतयेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्विन् यशसे ममर्पयेन्द्रावतीमुपचितिमिहावः अयं मूर्धा परमेष्ठी सुवर्चाः समानानामुत्तमश्लोको अस्तु आयुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निवेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमं पश्यति पुत्रं पश्यति पौत्रं प्रप्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति य उचैरदेवं वेद शतमानं भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सर्वेषां यजमानानाम् आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु अद्य व्यासादि सर्व धर्माचार्य देवता अनुग्रह प्रसाद सिद्धि द्वारा आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु तथास्तु।